राजु आचार्य कृत उल्का स्तोत्रम्। उल्का देवी मन्दमाता तारिणी रिपुघातिनी मोक्षकरीश्च रञ्जनी तारिका कष्टदायिनी रोगहन्त्री महाचण्डी नमस्ते पूतनाशिनी शिवप्रिया ज्ञानदात्री सिद्धिदा द्वन्द्वदायिनी पद्मावती रसायनी देवी अरिष्टदायिनी पवदुःखहरी पूर्णा दशचक्र निवासिनी तारका रजनी रिक्ता नृपकष्टप्रदायिनी रागिणी वीरनायिका नीलपर्वतवासिनी शनिमण्डलमध्यस्था कारिणी रिपुघातिनी मन्दगतिश्च अर्पणा दुष्टग्रह विमर्दिनी महाचण्डी गुह्यशक्ति सर्वारिष्टप्रणाशिनी चण्डेश्वर सुपूजिता श्मशानालयवासिनी शनि माता राशेश्वरी पार्याविलासरूपिणी दशा शान्तिकरी काली स्वस्थान भ्रंशकारिणी रम्बोरु रमणी भद्रा मन्ददोष निवारिणी गुह्यागम निरूपिता योगिनी गणचारिणी कर्मदा पिङ्गलमाता च कान्ति क्षयकारिणी ज्ञानदात्री महादेवी शनिमण्डलवासिनी। एतद्रजुकृतं स्तोत्रं महाशान्तिविदायकं ग्रहपीडा पहरणं सत्यं सत्यं न संशय इति राजु आचार्यकृत उल्का स्तोत्रम्।